श्रीसिद्धिविनायकाय नमः। अथ श्रीकुलदेवी स्तोत्र ध्यान। ॐ ध्यायेद्देवीं चतुर्भुजां खड्गखप्परधारिणीं त्रिनेत्रां चरमाम्बरां शिवशवपरोस्थितां विद्युज्ज्वालां मुण्डमालां सर्वदिशास्वरूपिणीं दुष्टदलिनीं शत्रुघातिनीं शिवप्रियां कुलशक्तिस्वरूपिणीम् ॐ ध्यायेद्देवीं दशभुजां महिषासुरघातिनीं स्वर्णाकारविभूषिणीं दिव्य रत्नसिंहासनस्थितां सर्वकुलरक्षिणीं महालक्ष्मीं विन्ध्यकैलासनिवासिनीं हरिप्रियामामृतामां लक्ष्मीं कुलशक्तिस्वरूपिणीम् ॐ ध्यायेद्देवीं द्विभुजां वीणापुस्तकधारिणीं श्वेताम्बरां श्वेतभूषणां श्वेतपुष्पसंस्थितां सर्वविद्यां सर्वमेधां सर्ववेदानां स्वरूपिणीं ज्ञानं विज्ञानं चक्षुदां देवीं ब्रह्मप्रियां कुलदेवी स्वरूपिणीम् ॐ ध्यायेद्देवीं महाशक्तिं सर्वकुलनिवासिनीं हरिहरब्रह्मप्रियां सर्वसंसारस्थितितारिणीं चतुर्भुजां दशभुजां च अष्टादशभुजां शुभां षोडशकलासंयुक्तां दुर्गां कुलशक्तिस्वरूपिणीम् ॐ नमस्ते श्रीकुलदेवी कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी वन्दे श्रीकुलपूज्या कुलाम्बा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी आदिशक्तिसमुद्भूता त्वया हि सम्पूर्णजगत् विश्ववन्द्यां महाघोरां त्राहि मां शरणागतं त्रैलोक्यहृदयं शोभे देवि त्वं परमेश्वरी भक्तानुग्रहकारिणी त्वं कुलदेवी नमोऽस्तुते महादेवप्रियङ्करी बालानां हितकारिणी कुलवृद्धिकरी माता त्राहि मां शरणागतम् चिदग्रीमण्डलसम्भूता राज्यवैभवकारिणी प्रकटितां सुरेशानि वन्दे त्वां राजगौरवां त्वदीये कुले जातः त्वामेव शरणं गतः त्वत्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे सर्वदास्माकं कुले भूयात् मङ्गलानुशासनं कुलाष्टकमिदं पुण्यं नित्यं यः सुकृती पठेत् तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरी कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी श्रीकुलदेव्यार्पणमस्तु। ध्यायेद्देवीं चतुर्भुजां खड्गखप्परधारिणीं त्रिनेत्रां चरमाम्बरां शिवशवपरोस्थितां विद्युज्ज्वालां मुण्डमालां सर्वदिशास्वरूपिणीं दुष्टदलिनीं शत्रुघातिनीं शिवप्रियां कुलशक्तिस्वरूपिणीम् ॐ ध्यायेद्देवीं दशभुजां महिषासुरघातिनीं स्वर्णाकारविभूषिणीं दिव्य रत्नसिंहासनस्थितां सर्वकुलरक्षिणीं महालक्ष्मीं विन्ध्यकैलासनिवासिनीं हरिप्रियामामृतामां लक्ष्मीं कुलशक्तिस्वरूपिणीम् ॐ
ध्यायेद्देवीं द्विभुजां वीणापुस्तकधारिणीं श्वेताम्बरां श्वेतभूषणां श्वेतपुष्पसंस्थितां सर्वविद्यां सर्वमेधां सर्ववेदानां स्वरूपिणीं ज्ञानं विज्ञानं चक्षुदां देवीं ब्रह्मप्रियां कुलदेवी स्वरूपिणीम् ॐ ध्यायेद्देवीं महाशक्तिं सर्वकुलनिवासिनीं हरिहर ब्रह्मप्रियां सर्वसंसारस्थितितारिणीं चतुर्भुजां दशभुजां च अष्टादशभुजां शुभां षोडशकलासंयुक्तां दुर्गां कुलशक्तिस्वरूपिणीम् ॐ नमस्ते श्रीकुलदेवी कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी वन्दे श्रीकुलपूज्या कुलाम्बा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी आदिशक्तिसमुद्भूता त्वया हि सम्पूर्णजगत् विश्ववन्द्यां महाघोरां त्राहि मां शरणागतं त्रैलोक्यहृदयं शोभे देवि त्वं परमेश्वरी भक्तानुग्रहकारिणी त्वं कुलदेवी नमोऽस्तु ते महादेवप्रियङ्करी बालानां हितकारिणी कुलवृद्धिकरी माता त्राहि मां शरणागतं चिदग्रिमण्डलसम्भूता राज्यवैभवकारिणी प्रकटितां सुरेशानि वन्दे त्वां राजगौरवां त्वदीये कुले जातः त्वामेव शरणं गतः त्वत्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे सर्वदास्माकं कुले भूयात् मङ्गलानुशासनं कुलाष्टकमिदं पुण्यं नित्यं यः सुकृती पठेत् तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरी कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी श्रीकुलदेव्यार्पणमस्तु ध्यायेद्देवीं चतुर्भुजां खड्गखप्परधारिणीं त्रिनेत्रां चरमाम्बरां शिवशवपरोस्थितां विद्युज्ज्वालां मुण्डमालां सर्वदिशास्वरूपिणीं दुष्टदलिनीं शत्रुघातिनीं शिवप्रियां कुलशक्तिस्वरूपिणीम् ॐ ध्यायेद्देवीं दशभुजां महिषासुरघातिनीं स्वर्णाकारविभूषिणीं दिव्य रत्नसिंहासनस्थितां सर्वकुलरक्षिणीं महालक्ष्मीं विन्ध्यकैलासनिवासिनीं हरिप्रियामामृतामां लक्ष्मीं कुलशक्तिस्वरूपिणीम् ॐ ध्यायेद्देवीं द्विभुजां वीणापुस्तकधारिणीं श्वेताम्बरां श्वेतभूषणां श्वेतपुष्पसंस्थितां सर्वविद्यां सर्वमेधां सर्ववेदानां स्वरूपिणीं ज्ञानं विज्ञानं चक्षुदां देवीं ब्रह्मप्रियां कुलदेवी स्वरूपिणीम् ॐ ध्यायेद्देवीं महाशक्तिं सर्वकुलनिवासिनीं हरिहर ब्रह्मप्रियां सर्वसंसारस्थितितारिणीं चतुर्भुजां दशभुजां च अष्टादशभुजां शुभां षोडशकलासंयुक्तां दुर्गां कुलशक्तिस्वरूपिणीम् ॐ नमस्ते श्रीकुलदेवी कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी
वन्दे श्रीकुलपूज्या कुलाम्बा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी आदिशक्तिसमुद्भूता त्वया हि सम्पूर्णजगत् विश्ववन्द्यां महाघोरां त्राहि मां शरणागतं त्रैलोक्यहृदयं शोभे देवि त्वं परमेश्वरी भक्तानुग्रहकारिणी त्वं कुलदेवी नमोऽस्तु ते महादेवप्रियङ्करी बालानां हितकारिणी कुलवृद्धिकरी माता त्राहि मां शरणागतं चिदग्रीमण्डलसम्भूता राज्यवैभवकारिणी प्रकटितां सुरेशानि वन्दे त्वां राजगौरवां त्वदीये कुले जातः त्वामेव शरणं गतः त्वत्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे सर्वदास्माकं कुले भूयात् मङ्गलानुशासनं कुलाष्टकमिदं पुण्यं नित्यं यः सुकृती पठेत् तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरी कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी श्रीकुलदेव्यार्पणमस्तु। ध्यायेद्देवीं चतुर्भुजां खड्गखप्परधारिणीं त्रिनेत्रां चरमाम्बरां शिवशवपरोस्थितां विद्युज्ज्वालां मुण्डमालां सर्वदिशास्वरूपिणीं दुष्टदलिनीं शत्रुघातिनीं शिवप्रियां कुलशक्तिस्वरूपिणीम् ॐ ध्यायेद्देवीं दशभुजां महिषासुरघातिनीं स्वर्णाकारविभूषिणीं दिव्य रत्नसिंहासनस्थितां सर्वकुलरक्षिणीं महालक्ष्मीं विन्ध्यकैलासनिवासिनीं हरिप्रियामामृतामां लक्ष्मीं कुलशक्तिस्वरूपिणीम् ॐ ध्यायेद्देवीं द्विभुजां वीणापुस्तकधारिणीं श्वेताम्बरां श्वेतभूषणां श्वेतपुष्पसंस्थितां सर्वविद्यां सर्वमेधां सर्ववेदानां स्वरूपिणीं ज्ञानं विज्ञानं चक्षुदां देवीं ब्रह्मप्रियां कुलदेवी स्वरूपिणीम् ॐ ध्यायेद्देवीं महाशक्तिं सर्वकुलनिवासिनीं हरिहरब्रह्मप्रियां सर्वसंसारस्थितितारिणीं चतुर्भुजां दशभुजां च अष्टादशभुजां शुभां षोडशकलासंयुक्तां दुर्गां कुलशक्तिस्वरूपिणीम् ॐ नमस्ते श्रीकुलदेवी कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी वन्दे श्रीकुलपूज्या कुलाम्बा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी आदिशक्तिसमुद्भूता त्वया हि सम्पूर्णजगत् विश्ववन्द्यां महाघोरां त्राहि मां शरणागतं त्रैलोक्यहृदयं शोभे देवि त्वं परमेश्वरी भक्तानुग्रहकारिणी त्वं कुलदेवी नमोऽस्तु ते महादेवप्रियङ्करी बालानां हितकारिणी कुलवृद्धिकरी माता त्राहि मां शरणागतं चिदग्रीमण्डलसम्भूता राज्यवैभवकारिणी प्रकटितां सुरेशानि वन्दे त्वां राजगौरवां त्वदीये कुले जातः त्वामेव शरणं गतः त्वत्वत्सलोऽहम् आद्ये
त्वं रक्ष रक्षाधुना पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे सर्वदास्माकं कुले भूयात् मङ्गलानुशासनम् कुलाष्टकमिदं पुण्यं नित्यं यः सुकृती पठेत् तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरी कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी श्रीकुलदेव्यार्पणमस्तु। ध्यायेत् देवीं चतुर्भुजां खड्गखप्परधारिणीं त्रिनेत्रां चरमाम्बरां शिवशवपरोस्थितां विद्युज्ज्वालां मुण्डमालां सर्वदिशास्वरूपिणीं दुष्टदलिनीं शत्रुघातिनीं शिवप्रियां कुलशक्तिस्वरूपिणीम् ॐ ध्यायेत् देवीं दशभुजां महिषासुरघातिनीं स्वर्णाकारविभूषिणीं दिव्य रत्नसिंहासनस्थितां सर्वकुलरक्षिणीं महालक्ष्मीं विन्ध्यकैलासनिवासिनीं हरिप्रियामामृतामां लक्ष्मीं कुलशक्तिस्वरूपिणीम् ॐ ध्यायेत् देवीं द्विभुजां वीणापुस्तकधारिणीं श्वेताम्बरां श्वेतभूषणां श्वेतपुष्पसंस्थितां सर्वविद्यां सर्वमेधां सर्ववेदानां स्वरूपिणीं ज्ञानं विज्ञानं चक्षुदां देवीं ब्रह्मप्रियां कुलदेवी स्वरूपिणीम् ॐ ध्यायेत् देवीं महाशक्तिं सर्वकुलनिवासिनीं हरिहरब्रह्मप्रियां सर्वसंसारस्थितितारिणीं चतुर्भुजां दशभुजां च अष्टादशभुजां शुभां षोडशकलासंयुक्तां दुर्गां कुलशक्तिस्वरूपिणीम् ॐ नमस्ते श्रीकुलदेवी कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी वन्दे श्रीकुलपूज्या कुलाम्बा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी आदिशक्तिसमुद्भूता त्वया हि सम्पूर्णजगत् विश्ववन्द्यां महाघोरां त्राहि मां शरणागतं त्रैलोक्यहृदयं शोभे देवि त्वं परमेश्वरी भक्तानुग्रहकारिणी त्वं कुलदेवी नमोऽस्तु ते महादेवप्रियङ्करी बालानां हितकारिणी कुलवृद्धिकरी माता त्राहि मां शरणागतं चिदग्रीमण्डलसम्भूता राज्यवैभवकारिणी प्रकटितां सुरेशानि वन्दे त्वां राजगौरवां त्वदीये कुले जातः त्वामेव शरणं गतः त्वत्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे सर्वदास्माकं कुले भूयात् मङ्गलानुशासनम् कुलाष्टकमिदं पुण्यं नित्यं यः सुकृती पठेत् तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरी कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी श्रीकुलदेव्यार्पणमस्तु। ध्यायेत् देवीं चतुर्भुजां खड्गखप्परधारिणीं त्रिनेत्रां चरमाम्बरां शिवशवपरोस्थितां विद्युज्ज्वालां मुण्डमालां सर्वदिशास्वरूपिणीं दुष्टदलिनीं शत्रुघातिनीं शिवप्रियां कुलशक्तिस्वरूपिणीम्
ॐ ध्यायेद्देवीं दशभुजां महिषासुरघातिनीं स्वर्णाकारविभूषिणीं दिव्य रत्नसिंहासनस्थितां सर्वकुलरक्षिणीं महालक्ष्मीं विन्ध्यकैलासनिवासिनीं हरिप्रियामामृतामां लक्ष्मीं कुलशक्तिस्वरूपिणीम् ॐ ध्यायेद्देवीं द्विभुजां वीणापुस्तकधारिणीं श्वेताम्बरां श्वेतभूषणां श्वेतपुष्पसंस्थितां सर्वविद्यां सर्वमेधां सर्ववेदानां स्वरूपिणीं ज्ञानं विज्ञानं चक्षुदां देवीं ब्रह्मप्रियां कुलदेवी स्वरूपिणीम् ॐ ध्यायेद्देवीं महाशक्तिं सर्वकुलनिवासिनीं हरिहरब्रह्मप्रियां सर्वसंसारस्थितितारिणीं चतुर्भुजां दशभुजां च अष्टादशभुजां शुभां षोडशकलासंयुक्तां दुर्गां कुलशक्तिस्वरूपिणीम् ॐ नमस्ते श्रीकुलदेवी कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी वन्दे श्रीकुलपूज्या कुलाम्बा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी आदिशक्तिसमुद्भूता त्वया हि सम्पूर्णजगत् विश्ववन्द्यां महाघोरां त्राहि मां शरणागतं त्रैलोक्यहृदयं शोभे देवि त्वं परमेश्वरी भक्तानुग्रहकारिणी त्वं कुलदेवी नमोऽस्तु ते महादेवप्रियङ्करी बालानां हितकारिणी कुलवृद्धिकरी माता त्राहि मां शरणागतम् चिदग्रीमण्डलसम्भूता राज्यवैभवकारिणी प्रकटितां सुरेशानि वन्दे त्वां राजगौरवां त्वदीये कुले जातः त्वामेव शरणं गतः त्वत्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे सर्वदास्माकं कुले भूयात् मङ्गलानुशासनं कुलाष्टकमिदं पुण्यं नित्यं यः सुकृती पठेत् तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरी कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी श्रीकुलदेव्यार्पणमस्तु ध्यायेद्देवीं चतुर्भुजां खड्गखप्परधारिणीं त्रिनेत्रां चरमाम्बरां शिवशवपरोस्थितां विद्युज्ज्वालां मुण्डमालां सर्वदिशास्वरूपिणीं दुष्टदलिनीं शत्रुघातिनीं शिवप्रियां कुलशक्तिस्वरूपिणीम् ॐ ध्यायेद्देवीं दशभुजां महिषासुरघातिनीं स्वर्णाकारविभूषिणीं दिव्य रत्नसिंहासनस्थितां सर्वकुलरक्षिणीं महालक्ष्मीं विन्ध्यकैलासनिवासिनीं हरिप्रियामामृतामां लक्ष्मीं कुलशक्तिस्वरूपिणीम् ॐ ध्यायेद्देवीं द्विभुजां वीणापुस्तकधारिणीं श्वेताम्बरां श्वेतभूषणां श्वेतपुष्पसंस्थितां सर्वविद्यां सर्वमेधां सर्ववेदानां स्वरूपिणीं ज्ञानं विज्ञानं चक्षुदां देवीं ब्रह्मप्रियां कुलदेवी स्वरूपिणीम् ॐ ध्यायेद्देवीं महाशक्तिं सर्वकुलनिवासिनीं हरिहरब्रह्मप्रियां सर्वसंसारस्थितितारिणीं
चतुर्भुजां दशभुजां च अष्टादशभुजां शुभां षोडशकलासंयुक्तां दुर्गां कुलशक्तिस्वरूपिणीम्। ॐ नमस्ते श्रीकुलदेवी कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी। वन्दे श्रीकुलपूज्या कुलाम्बा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी। आदिशक्तिसमुद्भूता त्वया हि सम्पूर्णजगत् विश्ववन्द्यां महाघोरां त्राहि मां शरणागतं। त्रैलोक्यहृदयं शोभे देवि त्वं परमेश्वरी भक्तानुग्रहकारिणी त्वं कुलदेवी नमोऽस्तु ते। महादेवप्रियङ्करी बालानां हितकारिणी कुलवृद्धिकरी माता त्राहि मां शरणागतं। चिदग्रिमण्डलसम्भूता राज्यवैभवकारिणी प्रकटितां सुरेशानि वन्दे त्वां राजगौरवां। त्वदीये कुले जातः त्वामेव शरणं गतः त्वत्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना। पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे सर्वदास्माकं कुले भूयात् मङ्गलानुशासनम्। कुलाष्टकमिदं पुण्यं नित्यं यः सुकृती पठेत् तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरी। कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी। श्रीकुलदेव्यार्पणमस्तु। ध्यायेत् देवीं चतुर्भुजां खड्गखप्परधारिणीं त्रिनेत्रां चरमाम्बरां शिवशवपरोस्थितां विद्युज्ज्वालां मुण्डमालां सर्वदिशास्वरूपिणीं दुष्टदलिनीं शत्रुघातिनीं शिवप्रियां कुलशक्तिस्वरूपिणीम्। ॐ ध्यायेत् देवीं दशभुजां महिषासुरघातिनीं स्वर्णाकारविभूषिणीं दिव्य रत्नसिंहासनस्थितां सर्वकुलरक्षिणीं महालक्ष्मीं विन्ध्यकैलासनिवासिनीं हरिप्रियामामृतामां लक्ष्मीं कुलशक्तिस्वरूपिणीम्। ॐ ध्यायेत् देवीं द्विभुजां वीणापुस्तकधारिणीं श्वेताम्बरां श्वेतभूषणां श्वेतपुष्पसंस्थितां सर्वविद्यां सर्वमेधां सर्ववेदानां स्वरूपिणीं ज्ञानं विज्ञानं चक्षुदां देवीं ब्रह्मप्रियां कुलदेवी स्वरूपिणीम्। ॐ ध्यायेत् देवीं महाशक्तिं सर्वकुलनिवासिनीं हरिहरब्रह्मप्रियां सर्वसंसारस्थितितारिणीं चतुर्भुजां दशभुजां च अष्टादशभुजां शुभां षोडशकलासंयुक्तां दुर्गां कुलशक्तिस्वरूपिणीम्। ॐ नमस्ते श्रीकुलदेवी कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी। वन्दे श्रीकुलपूज्या कुलाम्बा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी। आदिशक्तिसमुद्भूता त्वया हि सम्पूर्णजगत् विश्ववन्द्यां महाघोरां त्राहि मां शरणागतं। त्रैलोक्यहृदयं शोभे देवि त्वं परमेश्वरी भक्तानुग्रहकारिणी त्वं कुलदेवी नमोऽस्तु ते। महादेवप्रियङ्करी बालानां हितकारिणी
कुलवृद्धिकरी माता त्राहि मां शरणागतं चिदग्रिमण्डलसम्भूता राज्यवैभवकारिणी प्रकटितां सुरेशानि वन्दे त्वां राजगौरवां त्वदीये कुले जातः त्वामेव शरणं गतः त्वत्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे सर्वदास्माकं कुले भूयात् मङ्गलानुशासनं कुलाष्टकमिदं पुण्यं नित्यं यः सुकृती पठेत् तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरी कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी श्रीकुलदेव्यार्पणमस्तु। ध्यायेत् देवीं चतुर्भुजां खड्गखप्परधारिणीं त्रिनेत्रां चरमाम्बरां शिवशवपरोस्थितां विद्युज्ज्वालां मुण्डमालां सर्वदिशास्वरूपिणीं दुष्टदलिनीं शत्रुघातिनीं शिवप्रियां कुलशक्तिस्वरूपिणीम् ॐ ध्यायेत् देवीं दशभुजां महिषासुरघातिनीं स्वर्णाकारविभूषिणीं दिव्य रत्नसिंहासनस्थितां सर्वकुलरक्षिणीं महालक्ष्मीं विन्ध्यकैलासनिवासिनीं हरिप्रियामामृतामां लक्ष्मीं कुलशक्तिस्वरूपिणीम् ॐ ध्यायेत् देवीं द्विभुजां वीणापुस्तकधारिणीं श्वेताम्बरां श्वेतभूषणां श्वेतपुष्पसंस्थितां सर्वविद्यां सर्वमेधां सर्ववेदानां स्वरूपिणीं ज्ञानं विज्ञानं चक्षुदां देवीं ब्रह्मप्रियां कुलदेवी स्वरूपिणीम् ॐ ध्यायेत् देवीं महाशक्तिं सर्वकुलनिवासिनीं हरिहरब्रह्मप्रियां सर्वसंसारस्थितितारिणीं चतुर्भुजां दशभुजां च अष्टादशभुजां शुभां षोडशकलासंयुक्तां दुर्गां कुलशक्तिस्वरूपिणीम् ॐ नमस्ते श्रीकुलदेवी कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी वन्दे श्रीकुलपूज्या कुलाम्बा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी आदिशक्तिसमुद्भूता त्वया हि सम्पूर्णजगत् विश्ववन्द्यां महाघोरां त्राहि मां शरणागतं त्रैलोक्यहृदयं शोभे देवि त्वं परमेश्वरी भक्तानुग्रहकारिणी त्वं कुलदेवी नमोऽस्तु ते महादेवप्रियङ्करी बालानां हितकारिणी कुलवृद्धिकरी माता त्राहि मां शरणागतं चिदग्रिमण्डलसम्भूता राज्यवैभवकारिणी प्रकटितां सुरेशानि वन्दे त्वां राजगौरवां त्वदीये कुले जातः त्वामेव शरणं गतः त्वत्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे सर्वदास्माकं कुले भूयात् मङ्गलानुशासनं कुलाष्टकमिदं पुण्यं नित्यं यः सुकृती पठेत् तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरी कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी श्रीकुलदेव्यार्पणमस्तु।
ध्यायेद्देवीं चतुर्भुजां खड्गखप्परधारिणीं त्रिनेत्रां चरमाम्बरां शिवशवपरो स्थितां विद्युज्ज्वालां मुण्डमालां सर्वदिशास्वरूपिणीं दुष्टदलिनीं शत्रुघातिनीं शिवप्रियां कुलशक्तिस्वरूपिणीम् ॐ ध्यायेद्देवीं दशभुजां महिषासुरघातिनीं स्वर्णाकारविभूषिणीं दिव्य रत्नसिंहासनस्थितां सर्वकुलरक्षिणीं महालक्ष्मीं विन्ध्यकैलासनिवासिनीं हरिप्रियामामृतामां लक्ष्मीं कुलशक्तिस्वरूपिणीम् ॐ ध्यायेद्देवीं द्विभुजां वीणापुस्तकधारिणीं श्वेताम्बरां श्वेतभूषणां श्वेतपुष्पसंस्थितां सर्वविद्यां सर्वमेधां सर्ववेदानां स्वरूपिणीं ज्ञानं विज्ञानं चक्षुदां देवीं ब्रह्मप्रियां कुलदेवी स्वरूपिणीम् ॐ ध्यायेद्देवीं महाशक्तिं सर्वकुलनिवासिनीं हरिहरब्रह्मप्रियां सर्वसंसारस्थितितारिणीं चतुर्भुजां दशभुजां च अष्टादशभुजां शुभां षोडशकलासंयुक्तां दुर्गां कुलशक्तिस्वरूपिणीम् ॐ नमस्ते श्रीकुलदेवी कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी वन्दे श्रीकुलपूज्या कुलाम्बा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी आदिशक्तिसमुद्भूता त्वया हि सम्पूर्णजगत् विश्ववन्द्यां महाघोरां त्राहि मां शरणागतं त्रैलोक्यहृदयं शोभे देवि त्वं परमेश्वरी भक्तानुग्रहकारिणी त्वं कुलदेवी नमोऽस्तु ते महादेवप्रियङ्करी बालानां हितकारिणी कुलवृद्धिकरी माता त्राहि मां शरणागतं चिदग्रिमण्डलसम्भूता राज्यवैभवकारिणी प्रकटितां सुरेशानि वन्दे त्वां राजगौरवां त्वदीये कुले जातः त्वामेव शरणं गतः त्वत्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे सर्वदास्माकं कुले भूयात् मङ्गलानुशासनं कुलाष्टकमिदं पुण्यं नित्यं यः सुकृती पठेत् तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरी कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी श्रीकुलदेव्यार्पणमस्तु ध्यायेद्देवीं चतुर्भुजां खड्गखप्परधारिणीं त्रिनेत्रां चरमाम्बरां शिवशवपरो स्थितां विद्युज्ज्वालां मुण्डमालां सर्वदिशास्वरूपिणीं दुष्टदलिनीं शत्रुघातिनीं शिवप्रियां कुलशक्तिस्वरूपिणीम् ॐ ध्यायेद्देवीं दशभुजां महिषासुरघातिनीं स्वर्णाकारविभूषिणीं दिव्य रत्नसिंहासनस्थितां सर्वकुलरक्षिणीं महालक्ष्मीं विन्ध्यकैलासनिवासिनीं हरिप्रियामामृतामां लक्ष्मीं कुलशक्तिस्वरूपिणीम् ॐ ध्यायेद्देवीं द्विभुजां वीणापुस्तकधारिणीं श्वेताम्बरां श्वेतभूषणां श्वेतपुष्पसंस्थितां
सर्वविद्यां सर्वमेधां सर्ववेदानां स्वरूपिणीं ज्ञानं विज्ञानं चक्षुदां देवीं ब्रह्मप्रियां कुलदेवी स्वरूपिणीम् ॐ ध्यायेद्देवीं महाशक्तिं सर्वकुलनिवासिनीं हरिहरब्रह्मप्रियां सर्वसंसारस्थितितारिणीं चतुर्भुजां दशभुजां च अष्टादशभुजां शुभां षोडशकलासंयुक्तां दुर्गां कुलशक्तिस्वरूपिणीम् ॐ नमस्ते श्रीकुलदेवी कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी वन्दे श्रीकुलपूज्या कुलाम्बा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी आदिशक्तिसमुद्भूता त्वया हि सम्पूर्णजगत् विश्ववन्द्यां महाघोरां त्राहि मां शरणागतं त्रैलोक्यहृदयं शोभे देवि त्वं परमेश्वरी भक्तानुग्रहकारिणी त्वं कुलदेवी नमोऽस्तुते महादेवप्रियङ्करी बालानां हितकारिणी कुलवृद्धिकरी माता त्राहि मां शरणागतं चिदग्रिमण्डलसम्भूता राज्यवैभवकारिणी प्रकटितां सुरेशानि वन्दे त्वां राजगौरवां त्वदीये कुले जातः त्वामेव शरणं गतः त्वत्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे सर्वदास्माकं कुले भूयात् मङ्गलानुशासनं कुलाष्टकमिदं पुण्यं नित्यं यः सुकृती पठेत् तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरी कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी श्रीकुलदेव्यार्पणमस्तु ध्यायेद्देवीं चतुर्भुजां खड्गखप्परधारिणीं त्रिनेत्रां चरमाम्बरां शिवशवपरोस्थितां विद्युज्ज्वालां मुण्डमालां सर्वदिशास्वरूपिणीं दुष्टदलिनीं शत्रुघातिनीं शिवप्रियां कुलशक्तिस्वरूपिणीम् ॐ ध्यायेद्देवीं दशभुजां महिषासुरघातिनीं स्वर्णाकारविभूषिणीं दिव्य रत्नसिंहासनस्थितां सर्वकुलरक्षिणीं महालक्ष्मीं विन्ध्यकैलासनिवासिनीं हरिप्रियामामृतामां लक्ष्मीं कुलशक्तिस्वरूपिणीम् ॐ ध्यायेद्देवीं द्विभुजां वीणापुस्तकधारिणीं श्वेताम्बरां श्वेतभूषणां श्वेतपुष्पसंस्थितां सर्वविद्यां सर्वमेधां सर्ववेदानां स्वरूपिणीं ज्ञानं विज्ञानं चक्षुदां देवीं ब्रह्मप्रियां कुलदेवी स्वरूपिणीम् ॐ ध्यायेद्देवीं महाशक्तिं सर्वकुलनिवासिनीं हरिहरब्रह्मप्रियां सर्वसंसारस्थितितारिणीं चतुर्भुजां दशभुजां च अष्टादशभुजां शुभां षोडशकलासंयुक्तां दुर्गां कुलशक्तिस्वरूपिणीम् ॐ नमस्ते श्रीकुलदेवी कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी वन्दे श्रीकुलपूज्या कुलाम्बा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी आदिशक्तिसमुद्भूता
त्वया हि सम्पूर्णजगत् विश्ववन्द्यां महाघोरां त्राहि मां शरणागतं त्रैलोक्यहृदयं शोभे देवि त्वं परमेश्वरी भक्तानुग्रहकारिणि त्वं कुलदेवी नमोऽस्तु ते महादेवप्रियङ्करी बालानां हितकारिणि कुलवृद्धिकरी माता त्राहि मां शरणागतं चिदग्रिमण्डलसम्भूता राज्यवैभवकारिणि प्रकटितां सुरेशानि वन्दे त्वां राजगौरवां त्वदीये कुले जातः त्वामेव शरणं गतः त्वत्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे सर्वदास्माकं कुले भूयात् मङ्गलानुशासनं कुलाष्टकमिदं पुण्यं नित्यं यः सुकृती पठेत् तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरी कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी श्रीकुलदेव्यार्पणमस्तु। ध्यायेद्देवीं चतुर्भुजां खड्गखप्परधारिणीं त्रिनेत्रां चरमाम्बरां शिवशवपरोस्थितां विद्युज्ज्वालां मुण्डमालां सर्वदिशास्वरूपिणीं दुष्टदलिनीं शत्रुघातिनीं शिवप्रियां कुलशक्तिस्वरूपिणीम् ॐ ध्यायेद्देवीं दशभुजां महिषासुरघातिनीं स्वर्णाकारविभूषिणीं दिव्य रत्नसिंहासनस्थितां सर्वकुलरक्षिणीं महालक्ष्मीं विन्ध्यकैलासनिवासिनीं हरिप्रियामामृतामां लक्ष्मीं कुलशक्तिस्वरूपिणीं ॐ ध्यायेद्देवीं द्विभुजां वीणापुस्तकधारिणीं श्वेताम्बरां श्वेतभूषणां श्वेतपुष्पसंस्थितां सर्वविद्यां सर्वमेधां सर्ववेदानां स्वरूपिणीं ज्ञानं विज्ञानं चक्षुदां देवीं ब्रह्मप्रियां कुलदेवी स्वरूपिणीं ॐ ध्यायेद्देवीं महाशक्तिं सर्वकुलनिवासिनीं हरिहरब्रह्मप्रियां सर्वसंसारस्थितितारिणीं चतुर्भुजां दशभुजां च अष्टादशभुजां शुभां षोडशकलासंयुक्तां दुर्गां कुलशक्तिस्वरूपिणीं ॐ नमस्ते श्रीकुलदेवी कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी वन्दे श्रीकुलपूज्या कुलाम्बा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी आदिशक्तिसमुद्भूता त्वया हि सम्पूर्णजगत् विश्ववन्द्यां महाघोरां त्राहि मां शरणागतं त्रैलोक्यहृदयं शोभे देवि त्वं परमेश्वरी भक्तानुग्रहकारिणि त्वं कुलदेवी नमोऽस्तु ते महादेवप्रियङ्करी बालानां हितकारिणि कुलवृद्धिकरी माता त्राहि मां शरणागतं चिदग्रिमण्डलसम्भूता राज्यवैभवकारिणि प्रकटितां सुरेशानि वन्दे त्वां राजगौरवां त्वदीये कुले जातः त्वामेव शरणं गतः त्वत्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे सर्वदास्माकं कुले भूयात्
मङ्गलानुशासनं कुलाष्टकमिदं पुण्यं नित्यं यः सुकृती पठेत् तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरी। कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी। श्रीकुलदेव्यार्पणमस्तु। ध्यायेत् देवीं चतुर्भुजां खड्गखप्परधारिणीं त्रिनेत्रां चरमाम्बरां शिवशवपरोस्थितां विद्युज्ज्वालां मुण्डमालां सर्वदिशास्वरूपिणीं दुष्टदलिनीं शत्रुघातिनीं शिवप्रियां कुलशक्तिस्वरूपिणीम्। ॐ ध्यायेत् देवीं दशभुजां महिषासुरघातिनीं स्वर्णाकारविभूषिणीं दिव्य रत्नसिंहासनस्थितां सर्वकुलरक्षिणीं महालक्ष्मीं विन्ध्यकैलासनिवासिनीं हरिप्रियामामृतामां लक्ष्मीं कुलशक्तिस्वरूपिणीम्। ॐ ध्यायेत् देवीं द्विभुजां वीणापुस्तकधारिणीं श्वेताम्बरां श्वेतभूषणां श्वेतपुष्पसंस्थितां सर्वविद्यां सर्वमेधां सर्ववेदानां स्वरूपिणीं ज्ञानं विज्ञानं चक्षुदां देवीं ब्रह्मप्रियां कुलदेवी स्वरूपिणीम्। ॐ ध्यायेत् देवीं महाशक्तिं सर्वकुलनिवासिनीं हरिहरब्रह्मप्रियां सर्वसंसारस्थितितारिणीं चतुर्भुजां दशभुजां च अष्टादशभुजां शुभां षोडशकलासंयुक्तां दुर्गां कुलशक्तिस्वरूपिणीम्। ॐ नमस्ते श्रीकुलदेवी कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी। वन्दे श्रीकुलपूज्या कुलाम्बा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी। आदिशक्तिसमुद्भूता त्वया हि सम्पूर्णजगत् विश्ववन्द्यां महाघोरां त्राहि मां शरणागतं। त्रैलोक्यहृदयं शोभे देवि त्वं परमेश्वरी भक्तानुग्रहकारिणी त्वं कुलदेवी नमोऽस्तु ते। महादेवप्रियङ्करी बालानां हितकारिणी कुलवृद्धिकरी माता त्राहि मां शरणागतं। चिदग्रिमण्डलसम्भूता राज्यवैभवकारिणी प्रकटितां सुरेशानि वन्दे त्वां राजगौरवां। त्वदीये कुले जातः त्वामेव शरणं गतः त्वत्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना। पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे सर्वदास्माकं कुले भूयात् मङ्गलानुशासनं। कुलाष्टकमिदं पुण्यं नित्यं यः सुकृती पठेत् तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरी। कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी। श्रीकुलदेव्यार्पणमस्तु। ध्यायेत् देवीं चतुर्भुजां खड्गखप्परधारिणीं त्रिनेत्रां चरमाम्बरां शिवशवपरोस्थितां विद्युज्ज्वालां मुण्डमालां सर्वदिशास्वरूपिणीं दुष्टदलिनीं शत्रुघातिनीं शिवप्रियां कुलशक्तिस्वरूपिणीम्। ॐ ध्यायेत् देवीं दशभुजां महिषासुरघातिनीं स्वर्णाकारविभूषिणीं दिव्य
रत्नसिंहासनस्थितां सर्वकुलरक्षिणीं महालक्ष्मीं विन्ध्यकैलासनिवासिनीं हरिप्रियामामृतामां लक्ष्मीं कुलशक्तिस्वरूपिणीम् ॐ ध्यायेद्देवीं द्विभुजां वीणापुस्तकधारिणीं श्वेताम्बरां श्वेतभूषणां श्वेतपुष्पसंस्थितां सर्वविद्यां सर्वमेधां सर्ववेदानां स्वरूपिणीं ज्ञानं विज्ञानं चक्षुदां देवीं ब्रह्मप्रियां कुलदेवी स्वरूपिणीम् ॐ ध्यायेद्देवीं महाशक्तिं सर्वकुलनिवासिनीं हरिहरब्रह्मप्रियां सर्वसंसारस्थितितारिणीं चतुर्भुजां दशभुजां च अष्टादशभुजां शुभां षोडशकलासंयुक्तां दुर्गां कुलशक्तिस्वरूपिणीम् ॐ नमस्ते श्रीकुलदेवी कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी वन्दे श्रीकुलपूज्या कुलाम्बा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी आदिशक्तिसमुद्भूता त्वया हि सम्पूर्णजगत् विश्ववन्द्यां महाघोरां त्राहि मां शरणागतं त्रैलोक्यहृदयं शोभे देवि त्वं परमेश्वरी भक्तानुग्रहकारिणी त्वं कुलदेवी नमोऽस्तु ते महादेवप्रियङ्करी बालानां हितकारिणी कुलवृद्धिकरी माता त्राहि मां शरणागतम् चिदग्रीमण्डलसम्भूता राज्यवैभवकारिणी प्रकटितां सुरेशानि वन्दे त्वां राजगौरवां त्वदीये कुले जातः त्वामेव शरणं गतः त्वत्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे सर्वदास्माकं कुले भूयात् मङ्गलानुशासनं कुलाष्टकमिदं पुण्यं नित्यं यः सुकृती पठेत् तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरी कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी श्रीकुलदेव्यार्पणमस्तु ध्यायेद्देवीं चतुर्भुजां खड्गखप्परधारिणीं त्रिनेत्रां चरमाम्बरां शिवशवपरोस्थितां विद्युज्ज्वालां मुण्डमालां सर्वदिशास्वरूपिणीं दुष्टदलिनीं शत्रुघातिनीं शिवप्रियां कुलशक्तिस्वरूपिणीम् ॐ ध्यायेद्देवीं दशभुजां महिषासुरघातिनीं स्वर्णाकारविभूषिणीं दिव्य रत्नसिंहासनस्थितां सर्वकुलरक्षिणीं महालक्ष्मीं विन्ध्यकैलासनिवासिनीं हरिप्रियामामृतामां लक्ष्मीं कुलशक्तिस्वरूपिणीम् ॐ ध्यायेद्देवीं द्विभुजां वीणापुस्तकधारिणीं श्वेताम्बरां श्वेतभूषणां श्वेतपुष्पसंस्थितां सर्वविद्यां सर्वमेधां सर्ववेदानां स्वरूपिणीं ज्ञानं विज्ञानं चक्षुदां देवीं ब्रह्मप्रियां कुलदेवी स्वरूपिणीम् ॐ ध्यायेद्देवीं महाशक्तिं सर्वकुलनिवासिनीं हरिहरब्रह्मप्रियां सर्वसंसारस्थितितारिणीं चतुर्भुजां दशभुजां च अष्टादशभुजां शुभां षोडशकलासंयुक्तां दुर्गां
कुलशक्तिस्वरूपिणीम्। ॐ नमस्ते श्रीकुलदेवी कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी। वन्दे श्रीकुलपूज्या कुलाम्बा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी। आदिशक्तिसमुद्भूता त्वया हि सम्पूर्णजगत् विश्ववन्द्यां महाघोरां त्राहि मां शरणागतं। त्रैलोक्यहृदयं शोभे देवि त्वं परमेश्वरी भक्तानुग्रहकारिणी त्वं कुलदेवी नमोऽस्तुते। महादेवप्रियङ्करी बालानां हितकारिणी कुलवृद्धिकरी माता त्राहि मां शरणागतं। चिदग्रिमण्डलसम्भूता राज्यवैभवकारिणी प्रकटितां सुरेशानि वन्दे त्वां राजगौरवां। त्वदीये कुले जातः त्वामेव शरणं गतः त्वत्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना। पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे सर्वदास्माकं कुले भूयात् मङ्गलानुशासनम्। कुलाष्टकमिदं पुण्यं नित्यं यः सुकृती पठेत् तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरी। कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी। श्रीकुलदेव्यार्पणमस्तु। ध्यायेत् देवीं चतुर्भुजां खड्गखप्परधारिणीं त्रिनेत्रां चरमाम्बरां शिवशवपरोस्थितां विद्युज्ज्वालां मुण्डमालां सर्वदिशास्वरूपिणीं दुष्टदलिनीं शत्रुघातिनीं शिवप्रियां कुलशक्तिस्वरूपिणीम्। ॐ ध्यायेत् देवीं दशभुजां महिषासुरघातिनीं स्वर्णाकारविभूषिणीं दिव्य रत्नसिंहासनस्थितां सर्वकुलरक्षिणीं महालक्ष्मीं विन्ध्यकैलासनिवासिनीं हरिप्रियामामृतामां लक्ष्मीं कुलशक्तिस्वरूपिणीम्। ॐ ध्यायेत् देवीं द्विभुजां वीणापुस्तकधारिणीं श्वेताम्बरां श्वेतभूषणां श्वेतपुष्पसंस्थितां सर्वविद्यां सर्वमेधां सर्ववेदानां स्वरूपिणीं ज्ञानं विज्ञानं चक्षुदां देवीं ब्रह्मप्रियां कुलदेवी स्वरूपिणीम्। ॐ ध्यायेत् देवीं महाशक्तिं सर्वकुलनिवासिनीं हरिहरब्रह्मप्रियां सर्वसंसारस्थितितारिणीं चतुर्भुजां दशभुजां च अष्टादशभुजां शुभां षोडशकलासंयुक्तां दुर्गां कुलशक्तिस्वरूपिणीम्। ॐ नमस्ते श्रीकुलदेवी कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी। वन्दे श्रीकुलपूज्या कुलाम्बा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी। आदिशक्तिसमुद्भूता त्वया हि सम्पूर्णजगत् विश्ववन्द्यां महाघोरां त्राहि मां शरणागतं। त्रैलोक्यहृदयं शोभे देवि त्वं परमेश्वरी भक्तानुग्रहकारिणी त्वं कुलदेवी नमोऽस्तुते। महादेवप्रियङ्करी बालानां हितकारिणी कुलवृद्धिकरी माता त्राहि मां शरणागतं। चिदग्रिमण्डलसम्भूता
राज्यवैभवकारिणी प्रकटितां सुरेशानि वन्दे त्वां राजगौरवां त्वदीये कुले जातः त्वामेव शरणं गतः त्वत्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे सर्वदास्माकं कुले भूयात् मङ्गलानुशासनं कुलाष्टकमिदं पुण्यं नित्यं यः सुकृती पठेत् तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरी कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी श्रीकुलदेव्यार्पणमस्तु। ध्यायेद्देवीं चतुर्भुजां खड्गखप्परधारिणीं त्रिनेत्रां चरमाम्बरां शिवशवपरोस्थितां विद्युज्ज्वालां मुण्डमालां सर्वदिशास्वरूपिणीं दुष्टदलिनीं शत्रुघातिनीं शिवप्रियां कुलशक्तिस्वरूपिणीम् ॐ ध्यायेद्देवीं दशभुजां महिषासुरघातिनीं स्वर्णाकारविभूषिणीं दिव्य रत्नसिंहासनस्थितां सर्वकुलरक्षिणीं महालक्ष्मीं विन्ध्यकैलासनिवासिनीं हरिप्रियामामृतामां लक्ष्मीं कुलशक्तिस्वरूपिणीम् ॐ ध्यायेद्देवीं द्विभुजां वीणापुस्तकधारिणीं श्वेताम्बरां श्वेतभूषणां श्वेतपुष्पसंस्थितां सर्वविद्यां सर्वमेधां सर्ववेदानां स्वरूपिणीं ज्ञानं विज्ञानं चक्षुदां देवीं ब्रह्मप्रियां कुलदेवी स्वरूपिणीम् ॐ ध्यायेद्देवीं महाशक्तिं सर्वकुलनिवासिनीं हरिहरब्रह्मप्रियां सर्वसंसारस्थितितारिणीं चतुर्भुजां दशभुजां च अष्टादशभुजां शुभां षोडशकलासंयुक्तां दुर्गां कुलशक्तिस्वरूपिणीम् ॐ नमस्ते श्रीकुलदेवी कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी वन्दे श्रीकुलपूज्या कुलाम्बा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी आदिशक्तिसमुद्भूता त्वया हि सम्पूर्णजगत् विश्ववन्द्यां महाघोरां त्राहि मां शरणागतं त्रैलोक्यहृदयं शोभे देवि त्वं परमेश्वरी भक्तानुग्रहकारिणी त्वं कुलदेवी नमोऽस्तु ते महादेवप्रियङ्करी बालानां हितकारिणी कुलवृद्धिकरी माता त्राहि मां शरणागतं चिदग्रीमण्डलसम्भूता राज्यवैभवकारिणी प्रकटितां सुरेशानि वन्दे त्वां राजगौरवां त्वदीये कुले जातः त्वामेव शरणं गतः त्वत्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे सर्वदास्माकं कुले भूयात् मङ्गलानुशासनं कुलाष्टकमिदं पुण्यं नित्यं यः सुकृती पठेत् तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरी कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी श्रीकुलदेव्यार्पणमस्तु। ध्यायेद्देवीं चतुर्भुजां खड्गखप्परधारिणीं त्रिनेत्रां चरमाम्बरां
शिवशवपरो स्थितां विद्युज्ज्वालां मुण्डमालां सर्वदिशास्वरूपिणीं दुष्टदलिनीं शत्रुघातिनीं शिवप्रियां कुलशक्तिस्वरूपिणीम् ॐ ध्यायेद्देवीं दशभुजां महिषासुरघातिनीं स्वर्णाकारविभूषिणीं दिव्य रत्नसिंहासनस्थितां सर्वकुलरक्षिणीं महालक्ष्मीं विन्ध्यकैलासनिवासिनीं हरिप्रियामामृतामां लक्ष्मीं कुलशक्तिस्वरूपिणीम् ॐ ध्यायेद्देवीं द्विभुजां वीणापुस्तकधारिणीं श्वेताम्बरां श्वेतभूषणां श्वेतपुष्पसंस्थितां सर्वविद्यां सर्वमेधां सर्ववेदानां स्वरूपिणीं ज्ञानं विज्ञानं चक्षुदां देवीं ब्रह्मप्रियां कुलदेवी स्वरूपिणीम् ॐ ध्यायेद्देवीं महाशक्तिं सर्वकुलनिवासिनीं हरिहरब्रह्मप्रियां सर्वसंसारस्थितितारिणीं चतुर्भुजां दशभुजां च अष्टादशभुजां शुभां षोडशकलासंयुक्तां दुर्गां कुलशक्तिस्वरूपिणीम् ॐ नमस्ते श्रीकुलदेवी कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी वन्दे श्रीकुलपूज्या कुलाम्बा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी आदिशक्तिसमुद्भूता त्वया हि सम्पूर्णजगत् विश्ववन्द्यां महाघोरां त्राहि मां शरणागतं त्रैलोक्यहृदयं शोभे देवि त्वं परमेश्वरी भक्तानुग्रहकारिणी त्वं कुलदेवी नमोऽस्तु ते महादेवप्रियङ्करी बालानां हितकारिणी कुलवृद्धिकरी माता त्राहि मां शरणागतम् चिदग्रीमण्डलसम्भूता राज्यवैभवकारिणी प्रकटितां सुरेशानि वन्दे त्वां राजगौरवां त्वदीये कुले जातः त्वामेव शरणं गतः त्वत्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे सर्वदास्माकं कुले भूयात् मङ्गलानुशासनं कुलाष्टकमिदं पुण्यं नित्यं यः सुकृती पठेत् तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरी कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी श्रीकुलदेव्यार्पणमस्तु ध्यायेद्देवीं चतुर्भुजां खड्गखप्परधारिणीं त्रिनेत्रां चरमाम्बरां शिवशवपरो स्थितां विद्युज्ज्वालां मुण्डमालां सर्वदिशास्वरूपिणीं दुष्टदलिनीं शत्रुघातिनीं शिवप्रियां कुलशक्तिस्वरूपिणीम् ॐ ध्यायेद्देवीं दशभुजां महिषासुरघातिनीं स्वर्णाकारविभूषिणीं दिव्य रत्नसिंहासनस्थितां सर्वकुलरक्षिणीं महालक्ष्मीं विन्ध्यकैलासनिवासिनीं हरिप्रियामामृतामां लक्ष्मीं कुलशक्तिस्वरूपिणीम् ॐ ध्यायेद्देवीं द्विभुजां वीणापुस्तकधारिणीं श्वेताम्बरां श्वेतभूषणां श्वेतपुष्पसंस्थितां सर्वविद्यां सर्वमेधां सर्ववेदानां स्वरूपिणीं ज्ञानं विज्ञानं चक्षुदां देवीं
ब्रह्मप्रियां कुलदेवी स्वरूपिणीम्। ॐ ध्यायेद्देवीं महाशक्तिं सर्वकुलनिवासिनीं हरिहरब्रह्मप्रियां सर्वसंसारस्थितितारिणीं चतुर्भुजां दशभुजां च अष्टादशभुजां शुभां षोडशकलासंयुक्तां दुर्गां कुलशक्तिस्वरूपिणीम्। ॐ नमस्ते श्रीकुलदेवी कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी वन्दे श्रीकुलपूज्या कुलाम्बा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी आदिशक्तिसमुद्भूता त्वया हि सम्पूर्णजगत् विश्ववन्द्यां महाघोरां त्राहि मां शरणागतं त्रैलोक्यहृदयं शोभे देवि त्वं परमेश्वरी भक्तानुग्रहकारिणी त्वं कुलदेवी नमोऽस्तु ते महादेवप्रियङ्करी बालानां हितकारिणी कुलवृद्धिकरी माता त्राहि मां शरणागतं चिदग्रिमण्डलसम्भूता राज्यवैभवकारिणी प्रकटितां सुरेशानि वन्दे त्वां राजगौरवां त्वदीये कुले जातः त्वामेव शरणं गतः त्वत्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे सर्वदास्माकं कुले भूयात् मङ्गलानुशासनं कुलाष्टकमिदं पुण्यं नित्यं यः सुकृती पठेत् तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरी कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी श्रीकुलदेव्यार्पणमस्तु। ध्यायेद्देवीं चतुर्भुजां खड्गखप्परधारिणीं त्रिनेत्रां चरमाम्बरां शिवशवपरोस्थितां विद्युज्ज्वालां मुण्डमालां सर्वदिशास्वरूपिणीं दुष्टदलिनीं शत्रुघातिनीं शिवप्रियां कुलशक्तिस्वरूपिणीम्। ॐ ध्यायेद्देवीं दशभुजां महिषासुरघातिनीं स्वर्णाकारविभूषिणीं दिव्य रत्नसिंहासनस्थितां सर्वकुलरक्षिणीं महालक्ष्मीं विन्ध्यकैलासनिवासिनीं हरिप्रियामामृतामां लक्ष्मीं कुलशक्तिस्वरूपिणीम्। ॐ ध्यायेद्देवीं द्विभुजां वीणापुस्तकधारिणीं श्वेताम्बरां श्वेतभूषणां श्वेतपुष्पसंस्थितां सर्वविद्यां सर्वमेधां सर्ववेदानां स्वरूपिणीं ज्ञानं विज्ञानं चक्षुदां देवीं ब्रह्मप्रियां कुलदेवी स्वरूपिणीम्। ॐ ध्यायेद्देवीं महाशक्तिं सर्वकुलनिवासिनीं हरिहरब्रह्मप्रियां सर्वसंसारस्थितितारिणीं चतुर्भुजां दशभुजां च अष्टादशभुजां शुभां षोडशकलासंयुक्तां दुर्गां कुलशक्तिस्वरूपिणीम्। ॐ नमस्ते श्रीकुलदेवी कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी वन्दे श्रीकुलपूज्या कुलाम्बा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी आदिशक्तिसमुद्भूता त्वया हि सम्पूर्णजगत् विश्ववन्द्यां महाघोरां त्राहि मां शरणागतं
त्रैलोक्यहृदयं शोभे देवि त्वं परमेश्वरी भक्तानुग्रहकारिणि त्वं कुलदेवी नमोऽस्तु ते महादेवप्रियङ्करी बालानां हितकारिणि कुलवृद्धिकरी माता त्राहि मां शरणागतं चिदग्रिमण्डलसम्भूता राज्यवैभवकारिणि प्रकटितां सुरेशानि वन्दे त्वां राजगौरवां त्वदीये कुले जातः त्वामेव शरणं गतः त्वत्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे सर्वदास्माकं कुले भूयात् मङ्गलानुशासनं कुलाष्टकमिदं पुण्यं नित्यं यः सुकृती पठेत् तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरी कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी श्रीकुलदेव्यार्पणमस्तु।